ओम श्री गणेशाय नमः. हरि ओम. व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति. ओम श्री गणेशाय नमः. हरि ओम. व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति. ओम श्री गणेशाय नमः. हरि ओम. व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः
वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः
ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः
भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनंत गोविंदो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति ओम श्री गणेशाय नमः हरि ओम व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति ओम श्री गणेशाय नमः हरि ओम व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति ओम श्री गणेशाय नमः हरि ओम व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः
चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। वेङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। वेङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम।
व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यङ्कटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन
वेंकटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाच्चादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं
विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति। ओम श्री गणेशाय नमः। हरि ओम। व्यंकटेशो वासुदेवः प्रद्युम्नो अमितविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधराः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारा पुरातनः रमानाथो महीभर्ता भूधरा पुरुषोत्तमः चोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासा श्रीनिवासः श्रियः पतिः अच्युता अनन्तगोविन्दो विष्णोर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तिदं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्ये राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणे तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटादिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमो देवो न भूतो न भविष्यति।